अथर्वेदे द्वितीयाष्टके तृतीयोऽध्यायः। वसो रुद्रा पुरुमन्तो वृधन्ता दशस्य तन्नो वृषणामभिष्टौ दस्रा हयद्रेक्ण औचथ्यो वाम् प्रयत्सस्राथे अकमाभिरूति को वान्दाशत्सु मतये चिदस्यैव सूयद्धेथे नमसा पदे गोः विकृतमस्मे रेवतीः पुरन्धीः कामप्रेणे एव मनसाचरन्ता युक्तो हयद्वान्तौग्र्याय पेरुर्विमध्ये अर्णसोधायि वज्रः उपवामवशरणम् गमेयम् शूरो नाद्मपतयद्भिरेवैः उपस्तुतिरौचथ्यमुरुष्येन्वामाविमे पतत्रिणी विदुग्धा मामेधो दशजयश्चितोधाक् प्रयद्वाहम् बद्धस्म निखादतिक्षाम् न मागरन्नद्यो मातृतमादासायदीम् सुसमुग्धमबाधूः शिरो यदस्य त्रैतनो वितक्षत् स्वयम् दास उरो अंसावपिग्धा दीर्घतमा मामते योजुजुर्वान्दशमे युगे अपामर्थम् यतीनाम् ब्रह्मा भवति सारथिः प्रद्यावाः यज्ञैः पृथिवीऋता वृथा महीस्तुषे विदथेषु प्रचेतसा देवेभिर्ये देवपुत्रे सुदंससेत्था धिया वार्याणि प्रभूषतः उत मन्ये पितुरद्रुहो मनो मातुर्महिस्वतवस्तद्धवीमभिः सुरेतसा पितरा भूमचक्रतुरुप्रजाया अमृतम् वरीमभिः ते सूनवः स्वपसः सुदंससो मही जज्ञुर्मातराः पूर्वचित्तये स्थातुश्च सत्यम् जगतश्च धर्मणि पुत्रस्य पाथः पदमद्वयाविनः ते मायिनो ममिरे सुप्रचेतसो जामीसयो निमिथुना समोकसा नव्यम् तन्तु मातन्वते दिवि समुद्रे अन्तः कवयः सुदीतयाः तद्राधो अद्य सवितुर्वरेण्यम् वयम् देवस्य प्रसवे मनामहे अस्मभ्यम् द्यावा पृथिवी सुचेतुना रयिन्धत्तम् वसुमन्तम् शतग्विनम् ते हि द्यावा पृथिवी विश्वशम्भुवरतावरीरजसोधारयत्कवी सुजन्मनीधिषणे अन्तरीयते देवो देवी धर्मणा सूर्यः शुचिः उरुयचसा महिनी असश्चता पिता माता च भुवनानि रक्षतः सुधृष्टमेव पुष्ये येन रोदसी पिता यत्सेमभिरूपैरवासयत् स वह्निः पुत्रः पित्रोः पवित्रवान् पुनातिधीरो भुवनानि मायया धेनुम् च वृष्णिम् वृषभम् सुरेतसम् विश्वाः शुक्रम् पयो अस्य दुक्षत अयम् देवानामपसामपस्तमो यो जजानरोदसी विश्वशम्भुवा वियोममे रजसी सुक्रतूयजाजरेभिस्कम्भनेभिः समानृचे तेनो गृणाने महिनी महिश्रवाः क्षत्रन्द्या वा पृथिवीधासथो बृहत् येनाभिकृष्टीस्ततनाम विश्वः पनाय्यमोजो अस्मे समिन्वतम् किमु श्रेष्ठः किञ्यविष्ठो न आजगन् किमीयते दूत्या अङ्कद्यदोचिमा न निन्दिमतमसंयो महाकुलोऽग्ने भ्रातर्द्रुण विद्भूतिमोदिम एकम् चमसम् चतुरः कृणोत न तद्वो देवा अब्रुवन्तद्व आगमम् सौधन्वनायद्येवाकरिष्यथ साकम् देवैर्यज्ञासो भविष्यथ अग्निम् दूतम् प्रति यदब्रवीतनाश्वः कर्त्वो रथ उतेह कर्त्वाः धेनुः कर्त्वा युवशा कर्त्वा द्वातानि भ्रातरनुमः कृत्वेमसि चक्रवाम् सर्भवस्तदपृच्छत क्वेदभूद्यस्य दूतो न आजगन् यदा वाक्ष्यच्चमसाम् चतुरः कृतानादित्वष्टाग्नाः स्वन्तर्न्यानजे हनामैनाङ्गिति त्वष्टा यदब्रवीच्चमसंये देवपानमनिन्दिषुः अन्यानामानि गृह्णवते सुते स चान्यैरेनान् कन्यानामभिस्परत् इन्द्रो हरियुजे
अश्विनारथम् बृहस्पतिर्विश्वरोपामुपायत ऋभुर्विभावाजो देवाङ्गच्छतः स्वपसो यज्ञियम् भागमयीतन निश्चर्मणो गामरिणीतधीतिभिर्याजरन्दायुवशाता कृणोदन सौधन्वना अश्वादश्वमतक्षतयुक्त्वा रथमुपदेवाङ्गयातन इदमुदकम् पिबतेत्यब्रवीतनेदम् वाघा पिबता मुञ्जनेदनम् सौधन्वना यदि तन्नेव हर्यथ तृतीये एखासवने मादयाध्वै आपो भूयिष्ठा इत्येको अब्रवीदग्निर्भूयिष्ठ इत्यन्यो अब्रवीत् वधर्यन्तीम् बहुभ्यः प्रैको अब्रवीदृता वदन्तश्चमसाङ्गविंशत श्रोणामेक उदकम् गामवाजति मांसमेकः 50 सूनयाभृतम् आनिमृचश्च कृदेको अपाभरत् किम् स्वित्पुत्रेभ्यः पितरा उपावतुः उद्वत्स्वस्मा अकृणोत नातृणम् निवत्स्वपस्वपस्यया नरः अगोह्यस्य यदसस्तना गृहे तदद्येतर्भवो नानुगच्छथ सम्मील्य यद्भुवना पर्यसर्पत क्वस्वित्तात्या पितरा व आसतुः अशपतयः करस्नम् व आददेयः प्राब्रवीत् प्रोतस्मा अब्रवीतन सुषुप्माम् सर्ववस्तदपृच्छदागोह्यक इदन्नो अबोबुधत् श्वानम् वस्तो बोध इदारमब्रवीत् संवत्सर इदमद्याव्यक्षत दिवायान्तिमरुतो भूम्याग्निरयम् वातो अन्तरिक्षेण याति अर्भिर्याति वरुणः समुद्रैर्युष्माम् इच्छन्तः शवसो न पातः मानो मित्रो वरुणो अर्यमायुरिन्द्रर्भुक्षा मरुतः परीक्षन् यद्वाजिनो देवजातस्य सप्तेः प्रवक्ष्यामो विदथे वीर्याणि यन्निर्णिजारेक्णसा प्रावृतस्य रातिङ्ग्रभीताम् मुखतो नयन्ति सुप्रामजो मेम्यद्विश्वरूप इन्द्रापूष्णोः प्रियमप्येति पाथाः एषच्छागः पुरो अश्वेन वाजिना पूष्णो भागो नीयते विश्वदेव्यः अभिप्रियम् यत्पुरोडा समर्वतात् पृष्टेतेनम् सौश्रवसाय जिन्वति यद्धविष्यमृतुषो देवजानन्त्रिन्मानुषाः पर्यश्वन्नयन्ति अत्रापूष्णः प्रथमो भागयेति यज्ञम् देवेभ्यः प्रतिवेदयन्नजः होताध्वर्युरामया अग्निमिन्धोग्रावग्राभ उत शंस्तासु विप्रः तेन यज्ञेन स्वरम् कृतेन स्विष्टेन वक्षणा आपृणध्वम् योपपुरस्का उत ये योपवाहाश्च शालये अश्वयूपाय तक्षति ये चार्वते पचनम् सम्भरन्त्युतो तेषामभिगूर्तिर्न इन्वतो उपप्रागात् सुमन्मेधायिमन्मदेवानामाशा उपवीतपृष्ठः अन्वेनम् विप्राऋषयो मदन्ति देवानाम् पुष्टे चक्रमासु बन्धुम् यद्वाजिनो रामसन्दानमर्वतो याशीर्षण्यारशनारज्जुरस्य यद्वाघास्य प्रभृतमास्ये तृणम् सर्वाताते अपि देवेष्वस्तु यदश्वस्य क्रविशो मक्षिकाश यद्वास्वरौ स्वधितौ रिक्तमस्ति यद्धस्तयोश्चमितुर्यन्नखेषु सर्वाताते अपि देवेष्वस्तु यदुवध्यमुदरस्यापवाति य आमस्य क्रविशो गन्धो अस्ति सुकृतादच्छमितारः कृण्वन्तु तमेधम् श्रुतपाकम् पचन्तु यत्ते गात्रादग्निना पच्यमानादभिशूलन्यहतस्यावधावति मातद्भूम्यामाश्रिषन्मातृणेषु देवेभ्यस्तदुषद्भ्यो रातमस्तु ये वाजिनम् परिपश्यन्ति भक्वम् य ईमाहुः सुरभिर्निर्हरेति ये चार्वतो मांसभिक्षामुपासत उतो तेषामभिगूर्तिर्न इन्वतो यन्नेक्षणम् मांस्पजन्या उखायाया पात्राणि योष्ण आसेचनानि ओष्मण्या पिधाना चरूणामङ्गाः सूनाः परिभूषन्त्यश्वम् निक्रमणम् निषदनम् विवर्तनम् यच्च पड्वीशमर्वतः
यच्च पपौ यच्च घासिञ्जघास सर्वाता ते अपि देवेष्वस्तु मा त्वाग्निर्धनयेद्धूमगन्धिर्मोखाभ्राजन्त्यभिविक्तजघ्रीः इष्टम् वीतमभिगूर्तम् वषट्कृतम् तम् देवासः प्रतिगृह्णन्त्यश्वम् यदश्वा आजवास उपस्तृणन्ति धीवासं या हिरण्यान्यस्मै सन्दानमर्वन्तम् पड्बीशम् प्रिया देवेष्वायामयन्ति यत्ते सादे महसाशु कृतस्य पार्ष्ण्या वा कषया वा तुतोदा सृजेवता हविषो अध्वरेषु सर्वाता ते ब्रह्मणा सूदयामि चतुस्त्रिंशद्वाजिनो देवबन्धोर्वङ्क्रीरश्वस्य स्वधितिः समेति अच्छिद्रागात्रा वयुना कृणोत परुष्परुरनुघुष्याविशस्ता एकस्त्वष्टुरश्वस्याविशस्ताद्वायन्तारा भवतस्तथ ऋतुः या ते गात्राणाम् ऋतुथा कृणोमिताता पिण्डानाम् प्रजुहोम्यग्नौ मा त्वातपत्प्रिय आत्मा पियन्तम् मा स्वधितिस्तन्वा आदिष्ठिपत्ते मा ते गृध्नुरभिशस्तातिहाय छिद्रागात्राण्यसि नामिथोकः न वा उ एतन्म्रियसे नरिष्यसि देवाङ्गिरेषि पथिभिः सुगेभिः हरिते युञ्जापृषतीमभूतामुपास्थाद्वाजीधुरिरासभस्य सुगव्यन्नो वाजीस्वश्व्यम् पुंसः पुत्राम् उत विश्वापुषम् रयिम् अनागास्त्वन्नो अदितिः कृणोतु क्षत्रन्नो अश्वो वनताम् हविष्मान् यदक्रन्दः प्रथमम् जायमान उद्यन् समुद्रादुत वा पुरीशात् श्येनस्य पक्षा हरिणस्य बाहु उपस्तुत्यम् महि जातम् ते अर्वन् यमेन दत्तम् त्रितरेण मायुनगिन्द्र एनम् प्रथमो अर्ध्यतिष्ठत् गन्धर्वो अस्य दशनाम गृह्णात्सूरादश्वम् वसवो निरतष्ट असि यमो अस्यादित्यो अर्वमर्णसि त्रितो गुह्येन व्रतेन असि सोमेन समया विपृक्त आहुस्ते त्रीणि दिवि बन्धनानि त्रीणि त आहुर्दिवि बन्धनानि त्रीण्यप्सु त्रीण्यन्तः समुद्रे उतेव मे वरुणश्छन्त्यर्वन्यत्रात आहुः परमञ्जनित्रम् इमा ते वाजिन्नवमार्जनानीमा शफानाम् सनितुर्निधाना अत्राते भद्रारशना अपश्य मृतस्य या अभिरक्षन्ति गोपाः आत्मानन्ते मनसा रातजानामवो दिवा पतयन्तम् पतङ्गम् शिरो अपश्यम् पथिभिः सुगेभिररेणुभिर्जेहमानम् पतत्रि अत्राते रूपमुत्तममपश्यन् जिगीषमाणमिष आपदे गोः यदा ते मर्तो अनुभोगमानलादिग्रसिष्ठ ओषधीरजीगः अनुत्वा रथो अनुमर्यो अर्वन्ननुगावोऽनुभगः कनीनाम् अनुव्रातासस्तव सख्यमीयुरनुदेवाममिरे वीर्यन्ते हिरण्यशृङ्गो यो अस्य पादामनोजवा अमर इन्द्र आसीत् देवा इदस्य हविरज्यमाजन्यो अर्वन्तम् प्रथमो अध्यतिष्ठत् ईर्मान्तासः सिलिकमध्यमासः संशूरणासो दिव्यासो अत्याः हंसा इव श्रेणिशो यतन्ते यदाक्षिषुर्दिव्यमज्ञमश्वाः तव शरीरम् पतयिष्मर्वन्तव चित्तम् वात इव ध्रजीमान् तव शृङ्गाणि विष्ठिता पुरुत्रारण्येषु जर्भुराणाचरन्ति उपप्रागाच्छसनम् वाज्यर्वादेवद्रीचा मनसादीध्यानः अजः पुरोनीयते नाभिरस्यानुपश्चात् कवयो यन्ति रेफाः उपप्रागात् परमम् यत्सधस्थमर्वाङ्गच्छापितरम् मातरम् च अद्या देवाञ्जुष्टतमो हि गम्या अथाशास्ते दाशुषे वार्याणि अस्य वामस्य पलितस्य होतुस्तस्य भ्राता मध्यमो अस्त्यश्नाः तृतीयो भ्राता घृतपृष्ठो अस्यात्रा पश्यम् विष्पतिम् सप्तपुत्रम् सप्तयुञ्जन्ति रथमेकचक्रमेको अश्वो वहति सप्तनामा त्रिनाभिचक्रमजरमदर्वम् यत्रेमा विश्वाभुवनाधितस्थुः इमम् रथमधिये सप्ततस्थुः सप्तचक्रम् सप्त वहन्त्यश्वाः
सप्तस्वसारो अभिसन्नवन्ते यत्र गवान्निहिता सप्तनाम ओददर्श प्रथमम् जायमानमस्थन्वन्तय्यदनस्था बिभर्ति भूम्या असुरसृगात्मा क्वस्वित्को विद्वाम् समुपगात् प्रष्टुमेतत् पाकः पृच्छामि मनसा विजानम् देवानामेनानिहिता पदानि वत्से वष्कयेधि सप्ततन्तोऽन्वितप्तिरे कवय ओतवा ओ अचिकित्वाञ्चिकितुषश्चिदत्र कवीन् पृच्छामि विद्मनेन विद्वान् वियस्तस्तम् भषणिमारजाम् शिरस्य रूपे किमपि स्विदेकम् इह ब्रवीतु य ईमङ्गवेदास्य वामस्य निहितम् पदम् वेः शीर्ष्णः क्षीरम् दुःकृते गावो अस्य पौरिम् वसाना उदकम् पदापूः माता पितरमृत आवभाजधीत्यग्रे मनसा संहि जग्मे सा भत्सुर्गर्भरसा निविद्धा नमस्वन्त इदुपवाकमीयुः युक्ता मातासीद्धुरिदक्षिणाया अतिष्ठद्गर्भोर्जनीष्वन्तः अमीमेद्वत्सो अनुगामपश्यद्विश्वरूप्यम् 3 योजनेषु तिस्रो मातृस्त्रीन् पितॄन्बिभ्रदेक ऊर्ध्वस्पस्थौ नेमवग्लापयन्ति मन्त्रयन्ते दिवो अमुष्य पृष्ठे विश्वविदम् वाचमविश्वमिन्वाम् 12 नहि तज्जराय पर्वर्ति चक्रम् परिद्यामृतस्य आपुत्रा अग्ने मिथुनासो अत्र 720 तस्थुः पञ्चपादम् पितरम् 12 दिव आहुः परे अर्धे पुरीषिणम् अथे मे अन्य उपरे विचक्षणम् 7 चक्रे षडर आहुरर्पितम् पञ्चारे चक्रे परिवर्तमाने तस्मिन्नातस्थुर्भुवनानि विश्वा तस्य नाक्षस्तप्यते भूरिभारः सनादेवनशीर्यते सनाभिः सनेमि चक्रमजरम् विवावृतमुत्तानायाम् 10 युक्ता वहन्ति सूर्यस्य चक्षुरजसैत्यावृतम् तस्मिन्नार्पिता भुवनानि विश्वा साकञ्जानाम् 7थमाहुरेकजम् षडिद्यमार्षयो देवजा इति तेषामिष्टानि विहितानि धामशस्थात्रे रेजन्ते विकृतानि रूपशः स्त्रियः सतीस्तामुमे पुंस आहुः पश्य रक्षण्वान्न विचेतगन्धः कविर्यः पुत्रः स इमाजिकेतयस्ताविजानात् स पितुष्पिता सत् अवः परेण परेणावरेण पदावत्सम् बिभ्रति गौरुदस्थात् सा कद्रीचीकम् स्विदर्थम् परागात् क्वस्मित्सूते न हि यूचे अन्तः अवः परेण पितरञ्यो अस्यानुवेद परेणावरेण कवीयमानः क इह प्रवोचद्देवम् मनः कुतो अधिप्रजातम् ये अर्वाञ्चस्ताम् उपराच आहुर्ये पराञ्चस्ताम् अर्वाच आहुः इन्द्रश्च याचक्रतुः सोमतानि धुरानयुक्ता रजसो वहन्ति द्वासुपर्णा सयुजा सखाया समानम् वृक्षम् परिषस्वजाते तयोरन्यः पिप्पलम् स्वाद्वत्यनश्नन्नन्यो अभिचाकशीति यत्रासुपर्णा अमृतस्य भागमनिमेषम् विदथाभिस्वरन्ति इनो विश्वस्य भुवनस्य गोपाः समाधीरः पाकमत्राविवेश यस्मिन् वृक्षे मध्वदः सुपर्णानि विशन्ते सुवते चाधिविश्वे तस्येदाहुः पिप्पलम् स्वाद्वग्रे तन्नोन्न सद्यः पितरन्न वेद यद्गायत्रे अधिगायत्र माहितन्त्रैष्टुभाद्वात्रैष्टुभन्निरदक्षत यद्वा जगज्जगत्याहितम् पदञ्य इत्तद्विदुस्ते अमृतत्वमानशुः गायत्रेण प्रतिमिमीते अर्कमर्केण सामत्रैष्टुभेन वाकम् वाकेन वाकम् द्विपदा चतुष्पदाक्षरेण मिमते सप्तवाणीः जगता सिन्धुम् दिव्यस्तभायद्रथन्तरे सूर्यम् पर्यपश्यत् गायत्रस्य समिधस्तिस्र आहुस्ततो मह्ना प्ररिरिचे महित्वा उपह्वये सुदुघान्धेनुमेताम् सुहस्तो गोधुकुतलो हदेनाम् श्रेष्ठम् समम् सविता सा विषन्नोधीद्धो घर्मस्तदुषु प्रवोचम् हिम् कृण्वती वसुपत्नी वसूनाम् वत्समिच्छन्ति मनसाभ्यागात्
दुहामश्मिभ्याम् पयो अग्नेयम् सावर्धताम् महते सौभगाय गौरमेमेदनुवत्सम् विशन्तम् मूर्धानम् हिङ्गकृणोन्मातवाउ सृक्वाणम् कर्ममभिवावशानामिमातिमायुम् पयते पयोभिः अयम् सशिङ्क्ते येन गौरभिवृतामिमातिमायुम् भसनावधिश्रिता सा चित्तिभिर्निः चकारमर्त्यम् विद्युद्भवन्ती प्रतिमौरिमौहत अनच्छये तुरगातु जीवनेरध्रुवम् मध्य आपस्त्यानाम् जीवो मृतस्य चरति स्वधाभिरमर्त्यो मर्त्येनाशयोनिः अपश्यम् गोपामनिपद्यमानमाच पराच पथिभिश्चरन्तम् सध्रीचीः सविशोचीर्वसानावरीवर्ति भुवनेष्वन्तः य ईञ्चकारनसो अस्य वेदय ईन्ददर्श हि रुगिन्नु तस्मात् स मातुर्यो नापरिवीतो अन्तर्बहुः प्रजानिरृतिमाविवेश द्यौर्मे पिता जनितानाभिरत्र बन्धुर्मे माता पृथिवी महीयम् उत्तानयोश्चम्बोर्यो निरन्तरत्रापिता दुहितुर्गर्भमाधात् पृच्छामि त्वा परमन्तम् पृथिव्याः पृच्छामि यस्य भुवनस्य नाभिः पृच्छामि त्वा वृष्णो अश्वस्य रेतः पृच्छामि वाचः परमम् व्योम इयम् वेदिः परो अन्तः पृथिव्या अयम् यज्ञो भुवनस्य नाभिः अयम् सोमो वृष्णो अश्वस्य रेतो ब्रह्मायम् वाचः परमम् व्योम सप्तार्धगर्भा भुवनस्य रेतो विष्णोस्तिष्ठन्ति प्रदिशाभिधर्मणि ते धीतिभिर्मनसा ते विपश्चितः परिभुवः परिभवन्ति विश्वताः न विजानामि यदि वेदमस्मिन्निन्यः सन्नद्धो मनसा चरामि यदा मागन् प्रथमजारुतः स्यादिद्वाचो अश्नुवे भागमस्याः अपाम् प्राणेति स्वधया गृभीतो मर्त्यो मर्त्येनाशयोनिः ताशश्वम् ताविशूचीना वियन्तान्या अन्यम् चिक्युर्न निचिक्युरन्यम् ऋचो अक्षरे परमे व्यो मन्यस्मिन् देवा अधिविश्वे निषेदुः यस्तन्न वेद किमृचा करिष्यति य इत्तद्विदुस्त इमे समासते सूयवसाद्भगवती हि भूया अथो वयम् भगवन्तः स्याम अद्धितृणमग्ने विश्वदानीम् पिब शुद्धमुदकमाचरन्ति गौरीर्मिमाय सलिलानि तक्षत्येकपदी द्विपदी सा चतुष्पदी अष्टापदी नवपदी बभूवुषी सहस्राक्षरा परमे व्योमन् तस्याः समुद्रा अधिविक्षरन्ति तेन जीवन्ति प्रतिशश्चतस्रः तताक्षरत्यक्षरम् तद्विश्वमुपजीवति शकमयम् धूममारादपश्यम् विशोभता पर एनावरेण उक्षाणम् वृष्णिमपचन्त वीरास्तानि धर्माणि प्रथमान्यासन् त्रयः केशिन ऋतुथा विचक्षते संवत्सरेव पत एक एषाम् विश्वमेको अभिचष्टे शचीभिर्ध्रादिरेकस्य ददृशेन रूपम् चत्वारि वाक्परिमिता पदानि तानि विदुर्ब्राह्मणा ये मनीषिणाः गुहात्रीणि निहितानेऽङ्गयन्ति तुरीयम् वाचो मनुष्या वदन्ति इन्द्रम् मित्रम् वरुणमग्निमाहुरथो दिव्यः स सुपर्णो गरुत्मान् एकम् सद्विप्रा बहुधा वदन्त्यग्नीयमम् मातरिश्वानमाहुः कृष्णन्नियानम् हरयः सुपर्णा अपोवसानादिवमुत्पतन्ति त आववृत्रम् सदना घृतस्यादिघृतेन पृथिवी व्युद्यते 12 प्रथयश्चक्रमेकम् त्रीणि नभ्यानिक उतश्चिकेत तस्मिन् साकम् 300 शङ्कवोऽर्पिताः षष्टिर्न चलाचलासाः यस्ते स्तनः शशयो योमयो भूर्येण विश्वा पुष्यसि भार्याणि यो रत्नधावसु विद्यः सुदत्रः सरस्वतितमिह धातवेकः यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन् ते हनाकम् महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः समानमेतदुदकमुच्चैत्यवचाहभिः
भूमिम् पर्जन्याजिन्वन्ति जिन्वन्त्यग्नयाः दिव्यम् सुपर्णम् वायसम् बृहन्तमपाङ्गर्भम् दर्शतमोषधीनाम् अभीपतो वृष्टिभिस्तर्पयन्तम् सरस्वन्तमवसेजोहवीमि कया शुभा सवयसः सनीडाः समान्या मरुतः सम्मिमिक्षुः कया मतीकुत एतास एतेऽर्चन्ति शुष्मम् वृषणो वसूया कस्य ब्रह्माणि जुजुषुर्युवानः को अध्वरे मरुत आववर्त श्येनाङ्गिवध्रजतो अन्तरिक्षे केन महामनसारीरमाम कुतस्त्वमिन्द्रमाहिनः सन्नेको यासि सत्पते किन्त इत्था सम्पृच्छसे समराणः शुभानैर्वोचेस्तन्नो हरिवो यत्ते अस्मे ब्रह्माणि मे मतयः शंसुतासः शुष्म इयर्ति प्रभृतो मे अद्रीः आशासते प्रतिहर्यन्त्युक्थे मा हरीवहतस्तानो अच्छा अतो वयमन्तमेभिर्युजानाः स्वक्षत्रेभिस्तन्वा अशुम्भमानाः महोभिरेतान् उपयुज्महेन्विन्द्रस्वधामनुहिनो बभूथा वा अस्यावो मरुतस्वधासीद्यन्मामेकम् समधत्ता हि हत्ये अहम् ह्यो उग्रस्तविषस्तु विश्वान् विश्वस्य शत्रोरणमम् वधस्तैः भूरि चकर्थयुज्येभिरस्मे समानेभिर्वृषभपुंस्येभिः भूरिः कृणवा वाजमिष्ठेन्द्रक्रत्वा मरुतो यद्वशाम वधीम् वृत्रम् मरुत इन्द्रियेण स्वेन भामेन तपिशो बभूवान् अहमेतामनवे विश्वश्चन्द्राः सुगा अपश्चकरवज्रबाहुः अनुत्तमा ते मघवन्न किर्मुनत्वामाङ्गस्ति देवताविदानः न जायमानो न शते न जातो यानि करिष्या कृणु हि प्रवृद्धा एकस्य चिन्मे विद्ध्वा अस्तो यानुदधृष्वान् कृणमयी मनीषा अहम् ह्यो उग्रो मरुतो विदानो यानिच्यवमिन्द्र इदीश एषाम् अमन्दन्मा मरुतः सोमो अत्र यन्मेन रश्रुत्यम् ब्रह्मचक्र इन्द्राय विष्णे सुमखाय मह्यम् सख्ये सखायस्तन्वे तनूभिः एवेदेते प्रतिमारोचमाना अनेद्यश्रव एषो दधानाः सञ्चक्ष्यामरुतश्चन्द्रवर्णाच्छान्तमेच्छदयाथा च नूनम् कोऽन्वत्र मरुतो मामहेवः प्रयातन सखीङ्ग्रच्छा सखायः मन्मानि चित्रा अपि वातयन्त एषाम् भूतनवेदामृतानाम् आयद्दुवस्याद्दुवसेन कारुरस्मान् चक्रे मान्यस्य मेधा ओषु वर्तमरुतो विप्रमच्छेमा ब्रह्माणि चरितावो अर्चत् एष वस्तोमो मरुत इयङ्गीर्मान्दार्यस्य मान्यस्य कारोः एषायासीष्टतन्वे वयाम् विद्यामेषम् वृजनम् जीरदानुम् इति द्वितीयाष्टके तृतीयोऽध्यायः।